अमुपाता समसौरक्षद्वाराशि परमेश्वर प्रीत्यर्थं शून्यन्त देवतारावलं चन्द्रबलदेवलं विद्यावलन्त देवलक्ष्मीवरे हङ्ग्रिकस्त्रामि कलिगोत्रयमापात जम्बोदीपे बारवर्षप्रकण्डमिनो अश्मित्वनवहारिकचेतम्बस्नामदेवादरः ईशावसुनाम संवत्सरे दक्षिणायने तुलामासे आय्यनक्षत्रयुक्तायां सौम्यवासरयुक्तायां शुभयोगशुभकरणयमङ्गलविशेषणयुक्तायामस्यां शुभतिथौ मम कुटुम्बस्य यजमानस्य सकुटुम्बस्य सर्वाभीष्टसिद्ध्यर्थम् ऐनूर स्थलवासी ग्रामवासी तद्देशवासी क्षेम ऐश्वर्य अभिवृद्धिसिद्ध्यर्थम् आयुरारोग्य ऐश्वर्य कटाक्षसिद्ध्यर्थं सर्वाभीष्टसिद्ध्यर्थम् अखिलेश्वर स्वामी कृपा कटाक्षसिद्ध्यर्थं सर्पदेव अनुग्रहसिद्ध्यर्थं सर्पदेव परिपूर्ण कटाक्षसिद्ध अनुग्रहसिद्ध्यर्थं सर्पदेव पुण्याह वाचनं करिष्ये श्रीगुरुभ्यो नमः अस्मिन् कुम्भे ऋणं ध्यायामि आवाहयामि ऋणं ध्यायामि आवाहयामि ऋणं ध्यायामि आवाहयामि ओम शुद्धिकर्मणेस्तु यस्तु भवन्तु भ्रवन्तु शान्तियस्तु तुष्टियस्तु पुष्टियस्तु बुद्धियस्तु आरोग्यमस्तु आयुष्यमस्तु धनान्य समृद्धियस्तु पुण्याह जपं कर्मणे कर्मकृतं ब्राह्मणे स्वयं कर्मः स्वयं कुर्मः ओम वरुणाय नमः प्रेयसे नमः स्वरूपिणे नमः पापत्ये नमः मकरवाहनाय नमः जलाधिपते नमः वासवस्थाय नमः जुम्बगाय विद्महे वासवस्थाय नमः तन्नो वरुणः प्रचोदयात् ओम तदिक्राविण्णवकारिशं विष्णोरस्य वाजनस्वरूपिणां मुखाकृतमनायोगं चिदारिषा बहुष्टामय अभवस्थानवोर्जे तथा नामहेरणाय चतुर्वे योगशिवतमोरसस्य वाजदेहनः औषधीमादः तस्मात् रङ्गमामवोक्षिक्षयाजुनदाभो जनेदानः हिरण्यवर्णाशुजयपावाय सदकश्यवया चन्द्रः गर्भन्दद्रे विरूपातानावश्यकं स्वनापवन्दो शिवे नमः चक्षुषा भूतस्पृशो जम्मे बलमोरजत्तपवमानसवर्चन पवित्रेण विचक्षणीय पौरासपराधमा पुनन्दमनवोधिया पुनन्दविश्वायवः जातवेदा पवित्रवति यत्ते पवित्रमर्षति वितरमन्त्रा ब्रह्मतेन पुनीमहे भाव्याहं देवसविदः पवित्रेण समेन जान्तरस्सलीसामाब्राह् सोमसत्यान् समीच्य यमो राजा ब्रह्मणाभिः ओम द्रुपदादिभेन्मजानः स्नस्वातिमलादिवा पुतं पवित्रेण वाच्यम् आवश्यक्नन्दो महिनसः भोर्भवस्वः आमयावि चिन्निदा भोवे भेषजम् अकालमूर्तिहरणं सर्वव्याधिनिवारणं समस्तपापक्षयकरं हरणपादोदकं पावनं शुभम् ओम आत्मने नमः परमात्मने नमः जीवात्मने अनात्मने योगात्मने अन्तरात्मने नमः आत्मशुद्धर्थं शरीरशुद्धर्थं बिम्बशुद्धर्थं तस्मदेव पुण्याः वाचनं करिष्ये ओम तत्तेभ्यो देवेभ्यो नमः सर्वोपकरणानि प्रोक्ष्याम् आत्मानं च प्रोक्ष्य आमयावि चिन्नीता आभो वै अमीव जातनेः आपं सर्वस्य भेषजे भेषजमेवास्मै करोति सर्वमायुरेदि ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां त्वमस्तवस्तं ज्येष्ठराजं ब्रह्मणस्पदानशृण्वन्नोदिविश्वेदसादनम् ओम श्री महागणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्तिभ्यो सर्पेभ्यो देवेभ्यो नमः ओम नमः शिवाय सर्पे विश्वराजाय हरीश नामदेशाय लिंगचतुर्थायां विनीश नामदेशाय उत्तर नक्षत्रतायां शांता नामदेशाय उत्तर नक्षत्रतायां राधिका नामदेशाय लिंगचतुर्थायां अनिशा नामदेशाय पूर्व नक्षत्रतायां मणि नामदेशाय मगिर नक्षत्रतायां गिरीश नामदेशाय लिंगचतुर्थायां शिवमणि नामदेशाय लिंगचतुर्थायां सिंधुकुमार नामदेशाय पुराण नक्षत्रतायां सरस्वती नामदेशाय लिंगचतुर्थायां उज्ज्वला नामदेशाय त्रिकटा नक्षत्रतायां चंदिका नामदेशाय चौधरी नक्षत्रतायां मधु नामदेशाय उत्तरायण नक्षत्रतायां सुंदर नामदेशाय त्रिकटा नक्षत्रतायां संजय नामदेशाय पूर्व नक्षत्रतायां चौधरी नामदेशाय उत्तरायण नक्षत्रतायां श्रीनिवासन नामदेशाय रोहिणी नक्षत्रतायां सोना नामदेशाय अश्वती नक्षत्रतायां मणि नामदेशाय आइल्य नक्षत्रतायां लीला नामदेशाय मकर नक्षत्रतायां हरि नामदेशाय पूर्व नक्षत्रतायां भरत नामदेशाय चौधरी नक्षत्रतायां अखिला नामदेशाय मकर नक्षत्रतायां सत्या नामदेशाय त्रिवार नक्षत्रतायां सुनिता नामदेशाय पुराण नक्षत्रतायां अमिषा नामदेशाय त्रिवार नक्षत्रतायां निवेदिता नामदेशाय आइल्य नक्षत्रतायां उत्तरायण नक्षत्रतायां मंजू नामदेशाय उत्तर नक्षत्रतायां देवकुमार नामदेशाय पुराण नक्षत्रतायां सुनिता नामदेशाय पुराण नक्षत्रतायां सूर्यदेव नामदेशाय मकर नक्षत्रतायां मालविका नामदेशाय उत्तरायण नक्षत्रतायां विशाख नामदेशाय विशाख नक्षत्रतायां ज्योति नामदेशाय त्रिकटा नक्षत्रतायां वर्षा नामदेशाय त्रिवार नक्षत्रतायां बाबू नामदेशाय विट नक्षत्रतायां हर्षा नामदेशाय चतय नक्षत्रतायां सनल नामदेशाय मूल नक्षत्रतायां तुषार नामदेशाय रोहिणी नक्षत्रतायां सौरव नामदेशाय आइल्य नक्षत्रतायां मिनी नामदेशाय विट नक्षत्रतायां राजू नामदेशाय उत्तरायण नक्षत्रतायां वासव नामदेशाय त्रिकटा नक्षत्रतायां जगदीश नामदेशाय आइल्य नक्षत्रतायां देवीकुमार नामदेशाय आत्म नक्षत्रतायां आइल्य नक्षत्रतायां अभय नामदेशाय उत्तरायण नक्षत्रतायां बाबू नामदेशाय त्रिवार नक्षत्रतायां ऐश्वर्या नामदेशाय मूल नक्षत्रतायां आदिरा नामदेशाय त्रिवार नक्षत्रतायां ऐश्वर्या नामदेशाय विशाख नक्षत्रतायां कृष्णराज नामदेशाय त्रिवार नक्षत्रतायां राधिका नामदेशाय अनिल नक्षत्रतायां रेणुका नामदेशाय मकर नक्षत्रतायां
कुञ्जन नामदशा मगीर नक्षत्रायां कविता नामदशा आयुल्य नक्षत्रायां मणिकंठ नामदशा पोराड नक्षत्रायां यदा नामदशा ज्योति नक्षत्रायां मंजू नामदशा उत्तर नक्षत्रायां अभय नामदशा पूर्वोत्तर नक्षत्रायां अन्विदा नामदशा अत्त नक्षत्रायां मुरली नामदशा आयुल्य नक्षत्रायां शशि नामदशा त्रिकटा नक्षत्रायां अर्जुन नामदशा रोहिणी नक्षत्रायां अजय नामदशा त्रिकटा नक्षत्रायां अंजिमा नामदशा मगीर नक्षत्रायां अमरिया नामदशा रोहिणी नक्षत्रायां रंजित नामदशा पूर्वोत्तर नक्षत्रायां प्रीता नामदशा अनिल नक्षत्रायां उत्तन नामदशा त्रिकटा नक्षत्रायां चंद्रशेखर नामदशा अश्वति नक्षत्रायां सुनीता नामदशा भरणी नक्षत्रायां स्वामीनाथन नामदशा मूल नक्षत्रायां शशीन्द्र नामदशा रेवती नक्षत्रायां दिया नामदशा चित्रा नक्षत्रायां राजेश नामदशा रेवती नक्षत्रायां अनिश कुमार नामदशा भोर नक्षत्रायां रोहित नामदशा मगीर नक्षत्रायां श्रीजा नामदशा मूल नक्षत्रायां राजन नामदशा रेवती नक्षत्रायां जयलक्ष्मी नामदशा विशाख नक्षत्रायां मणिकंठ नामदशा ज्योति नक्षत्रायां विष्णुदास नामदशा ज्योति नक्षत्रायां कीर्तना नामदशा मकर नक्षत्रायां अक्षया नामदशा मकर नक्षत्रायां वनदुर्गा देवी देवी क्षेत्र नामधेयस्य प्रदीप नामदशा उत्तर नक्षत्रायां अभिलाष नामदशा आयुध नक्षत्रायां दक्ष नामदशा त्रिवार नक्षत्रायां दामोदरन नामदशा विशाख नक्षत्रायां शोभना नामदशा भरणी नक्षत्रायां पत्नी नामदशा आयुध नक्षत्रायां शारदा नामदशा मगीर नक्षत्रायां गोविंद नामदशा उत्तरायण नक्षत्रायां प्रेमा नामदशा रेवती नक्षत्रायां रोहन नामदशा उत्तरायण नक्षत्रायां रिचा नामदशा मगीर नक्षत्रायां अंजना नामदशा पोराड नक्षत्रायां गीता नामदशा ज्योति नक्षत्रायां अभित नामदशा मगीर नक्षत्रायां उमाकांत नामधेयस्य उत्तरताय नक्षत्रायां नयना नामदशा अश्वति नक्षत्रायां आशिका नामदशा उत्तर नक्षत्रायां उत्तरायण नक्षत्रायां विहा नामदशा अश्वति नक्षत्रायां दिव्या नामदशा आयुल्य नक्षत्रायां चंद्रन नामदशा ज्योति नक्षत्रायां सुरेश नामदशा पूर्वोत्तर नक्षत्रायां शोभना नामदशा अनिल नक्षत्रायां नारायणगुट्टे नामदशा उत्तरायण नक्षत्रायां सरुण नामदशा विट नक्षत्रायां आशिका नामदशा आयुल्य नक्षत्रायां सुनील नामदशा भरणी नक्षत्रायां मिनु नामदशा पूर्वोत्तर नक्षत्रायां पालय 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 मुरलीधर नामधेयस्य पूर्व नक्षत्र यदा नामदशा रेवती नक्षत्रायां ओम अनंत नारायण नामधेयस्य उत्तर नक्षत्रायां वासुदेवन नामधेयस्य उत्तरायण नक्षत्रायां ओम रंगनाथ नामधेयस्य मूल नक्षत्रायां सदी नामधेयस्य चित्रा नक्षत्रायां ओम पालय पालय साज्योम आयुर्वर्धे वर्धे वर्धे सकल दोष निवर्तत्तम आयुरारोग्य ऐश्वर्य कटाक्ष सिद्ध्यर्थं सर्वाभिष्ट सिद्ध्यर्थं सर्पदेव कृपा कटाक्ष सिद्ध्यर्थं अनुग्रह सिद्ध्यर्थं सर्वाभिष्ट सिद्ध्यर्थं आयुरारोग्य ऐश्वर्य कटाक्ष सिद्ध्यर्थं सर्पदेव क्षीराभिषेक आयुल्य पूजा क्षीराभिषेक अष्टोत्तरत्नदा शक्ति पूजान् करिष्ये ओम सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपाल तमोमिं वक्षतो वृत्वा अत्यदशदशाङ्कुलं पुरुषये वेदकं सर्वं यद्बोधं मेच्छभव्यं सामृतत्वस्ते जानः तन्नेना द्रोहते यदावानस्य महिमान् रोज्यायाकं च पुरुषान् पादोऽस्ति विश्वभूतानि विपादस्यामृतं दिविः विपाद ऊर्ध उदे पुरुषः पादोऽस्तेहाववात्मनः तदो विश्वं विक्रामवद साधनानशने अपि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अतिरिच्यतः पश्चात् भूमिमतो पुरः यद्पुरुषेण हविषाः देवा यज्ञमदन्नुता असन्तोऽस्याधिराज्यं ग्रीष्म यद्धा शरद्दभिः सप्तास्यासन् परिदेयः सप्तसमदकृताः देवा यद्यज्ञन्तन् द्वानाः अपत्यन् पुरुषन् वशुं तय्यज्ञमर्षि प्रोक्षन् पुरुषन् जातमग्रदः येन देवा जयन्त साध्यार्षयच्छे तस्माज्ञाः सर्वतः तस्सामानि जज्ञरे चन्दागं सदज्ञरे तस्मादजायत तस्मादश्चाजायन्त एकेजो भयादतः गावो हजज्ञरे तस्माज्जात अजावयः यत्पुरुषं विदधुः तदिदाव्यकल्पयन् मुगञ्जमस्य गौबाहो बाहुरूपादाबुच्यते ब्राह्मणोः सिमुखमासीत् बाहुराजन्यकृतः पूरु तदस्य यद्वैश्यः अद्यागं सूर्यो जायत चन्द्रमामनसो जातः चक्षुः सूर्यो जायत मुखागिन्द्रश्चाग्निश्च प्राणाद्धायत जायत नाभ्याः आसीदन्तरिक्षं विष्णौ जौसो वर्तता मध्यां भूमिर्दिशस्तोत्राद तदा लोकागम कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्वरस्तात् तमेवं विद्वानमृतः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्
एहिनागम्मशमानः यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्बोधप्रतिवीरसाहत्याम् विश्वकर्मणः समवर्तताधि तस्य त्वष्टाभिडद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसत्वरस्तात् तमेवं विद्वानमृहभवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बखता विजायते तस्य दीर्घात् परिजानिन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्यो आदपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्महे त्वं ब्राह्मं जनेन्द्र देवाः क्रेदत ब्रुवन् हस्तैवं ब्राह्मणो विद्यात् अस्य देवाः सन्नशे ईश्चते लक्ष्मीश्चवत्न्यौ होरात्रे पार्श्वे नक्षत्राणि रोमं विष्णुव्यात्तं तं मनिषाणाम् अमं मनिषाणां सर्वं मनिषाणां सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं तं नारायणं देवमक्षरं परमं पदं तदपरमा नित्यं विश्वं नारायणगं हरिं स्वमेवेदं बृहद्विश्वमुपजीवते अतिं विश्वस्यात्मेश्वरगं शाश्वतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरो ध्यानं नारायणपरः यस्य किञ्चस्य सर्वं दृश्यते जोयते पिबाम् अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमुपयङ्कविकं समुद्रेन्दं विश्वशम्भवं पत्तकोशप्रतीकाशकमृतेन चाप्युतोमुखम् अतो दृष्टापि तस्यान्त्येनाभ्यामुरतिष्ठति कालमालाकुलं पादे विश्वस्यायतनं महद सन्ततकं शिलाविष्टुलभस्याघोषसन्निभं तस्याहं देशिशिरकं भोक्तुं दक्षिं सर्वं प्रतिष्ठितं तस्य मध्ये महानिज्ञर्विश्वाच विश्वतोमुखः गोकृपद्विजयन्नादारमस्तवे हृदयगोर्धमधिध्याये यस्मे सत्यसन्तता सन्दापैते नमः शिवाय ओम सप्राजाय सत्सफलाय देवी तन्नो आनन्दः प्रचोदयात् सर्वराशो गोत्रोद्भवस्य सर्वनक्षत्रयुक्तायां शुभयोग एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ मम कुटुम्बस्य यजमानस्य कुटुम्बस्य सर्वाभिष्टसिद्ध्यर्थं सकल सर्पदोषनिवर्तर्थम् आयुरारोग्य ऐश्वर्यकटाक्षसिद्ध्यर्थं सकल माङ्गल्यभाग्यसिद्ध्यर्थं सन्तानभाग्यसिद्ध्यर्थं विद्याभाग्यसिद्ध्यर्थं तोळिल्भाग्यसिद्ध्यर्थं सर्वकार्यदर्शनवर्तर्थं आयुरारोग्य ऐश्वर्यकटाक्षसिद्ध्यर्थं सकल सर्प सकल दृष्टिदोषनिवर्तर्थं सकल मृत्युदोषनिवर्तर्थं सर्वाभिष्टसिद्ध्यर्थं सर्पदेव कृपाकटाक्षसिद्ध्यर्थं सर्पदेव अष्टोत्तरशक्तिपूजां करिष्ये ओम अनंताय नमः ओम कार्कोणगाय नमः ओम तक्षकाय नमः ओम कपिलाय नमः ओम वत्साय नमः ओम महापद्माय नमः ओम वृषभारूढाय नमः ओम वृषभराजाय नमः ओम परमेश्वराय नमः ओम महादेवाय नमः नानाविधपरिमलपत्रपुष्पान् समर्पयामि ओम वृषभराजाय विद्महे सहस्रफणाय धीमहि तन्नो अनन्तप्रचोदयात् सर्पदेवधूपं ग्रापयामि ओम धुर्वसधुर्वन्दोस्मानं पन्युतमञ्जट्टदमं पन्युतमं सर्पदेव धूपमां ग्रापयामि दीपं दर्शयामि
ധൂപദീപാനന്തരം ആചമനീയം സമർപ്പയാമി. തത്വേഭ്യോ ദേവേഭ്യോ നമഃ. നാളികേരകണ്ഠത്തിന് കൃതീഫലം ക്ഷീരപായസം ക്ഷീരം മഹാനിവേദം നിവേദയാമി. 5 മിനിറ്റ്. സർവവിദ്യാനാമീശ്വര സർവഭൂതാനാം ബ്രഹ്മാധിപതിർബ്രഹ്മണോധിപതിർബ്രഹ്മോ മേ സദാശിവം. ഓം സോമോപായതസ്യ രാജമാദത്തേ രാസം രാജ്യോ വാ സോമൈ നേജതേ ദേവദ്രാമേതാന ഹവീഹം സുഭവന്തേ ഏതാകം ദോവൈ ദേവാനാഹം സവാഹ സവാം പ്രയച്ഛന്തേ സംപരസ്വന്തേ രാജ്യായ ദേവസുരാജാ ഭവതി. ഓം വൃഷഭരാജായ വിദ്മഹേ സഹസ്രഫണായ ധിമഹി തന്നോ അനന്തഃ പ്രചോദയാത്. ഓം വൃഷഭരാജായ വിദ്മഹേ ചക്ഷുശ്രവണായ ധീമഹി തന്നോ അനന്തഃ പ്രചോദയാത്. തത്തേഭ്യോ ദേവേഭ്യോ നമഃ. തത്പദേവ കർപ്പൂരനീരാഞ്ജനം പ്രദർശയാമി. ഓം തത്തേഭ്യോ ദേവേഭ്യോ നമഃ. അകാലമൃത്യുഹരണം സർവവ്യാധി നിവാരണം സമസ്തപാപക്ഷേത്രം സർപ്പദേവ പാദോദകം പാവനം ശുഭം. വരൂ. ഇല കൊണ്ടുവന്നില്ല. 2-3 പീസ് തരും. ബാക്കിയുള്ള തിരുമേനി കൊടുത്തോ കേട്ടാ. ഞാൻ കിട്ടാത്തവർ തീർത്ഥം തിരുമേനി തരും മേടിച്ചോളൂ കേട്ടാ. തിരുമേനി തരും മേടിച്ചോളൂ. ഡബയിലൊക്കെ കൊടുത്തു കേട്ടാ തിരുമേനി. കേട്ടാ. ഓ ഇവിടെ ഉണ്ടോ? കൈയ്യെടുക്കും ഒരു മിനിറ്റ്. തൊടരുത് കേട്ടാ, തൊടരുത് പ്ലീസ്. ഇനി വാ പിടിക്കും. അതാ അങ്ങോട്ട് തട്ടിലിട്ടോ
ഒരു മൊബൈലുകൾ വെച്ച് മറക്കണ്ട. എനിക്ക് പഴം കിട്ടിയ പിന്നെ തീർത്തം അടിച്ചോ മേടിച്ചോളൂ കേട്ടോ. പഴം കിട്ടിയോ? തൈലത്തിന് ഡബിൾ ആളുണ്ടാവും. 5 മാസം പോലെ ഉണ്ടാവും. ഇന്നും നല്ലതല്ലേ? ഇന്ന് മണ്ണാർശാല ആയില്ലേ? ഇന്ന് ആരും അത്ര കാണാൻ എന്താ വിശേഷം? അതെ അതെ. ഇതിനാണ് ചെതൽ കയറിയുണ്ടോ? ഇത്രയും ഭാഗം തൊലി പോയി. രക്ഷപ്പെടും തോന്നുന്നു. ഞാൻ ഇന്നലെ ചോക്ക് വരച്ചു. ചോക്കല്ല, ഇത് ചാണകം പിന്നാകുമ്പോ വാങ്ങണേ. അവിടെ നിന്ന് മേടിക്കണം. പ്രസാദിന്റെ ഏട്ടൻ്റെ കടയിൽ നിന്ന്. എവിടെ? അതാരോ പിടിച്ച് വലിച്ചാണ് ഞാൻ പറഞ്ഞത്. വടിയൊക്കെ ഞാൻ തല്ലി കുടിച്ചേ. ഇല്ല ഇല്ല. പൂച്ച മൂത്രം ഒഴിക്കും.